नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य षष्ठभागस्य विषये आलोचनां कुर्मः। एतस्य षष्ठभागस्य विषयस्य नाम भवति पुनर्वस्वात्रेयः। तर्हि अयान्तु विषयारम्भं कुर्मः। पश्चिम जगति यदा चिकित्सा क्षेत्रे हिपोक्रेटिस् आयुर्वेदस्य विषये प्रसिद्धिम् अगमत्, तस्मात् बहुकालात् प्राक् भारते अनेके आयुर्वेदाचार्याः आसन्। तेषु आत्रेयः अन्यतमः भवति। अयं चात्रेयः भारते चिकित्सा विज्ञानस्य प्रचारं कारितवान्। तदा आत्रेयस्य नाम पुनर्वसुः अभूत्, किन्तु संसारे स आत्रेयः नाम्ना प्रथितः जातः। तत्कालः ईशापूर्वः अष्टमशताब्दीति मन्यते। अत्रि ऋषेः पुत्रः अथवा वंशजः स्यात् अयम् आत्रेयः, तस्मात् आत्रेय नाम्ना ज्ञायते। संभवतः भारतस्य विशाल व्यवस्थित आयुर्वेद विज्ञानस्य तुलनायां हिपोक्रेटिस् महोदयस्य हिपोक्रेसी ज्ञान प्रदर्शनयोः पर्यायः समभवत्। पुनर्वसुः आत्रेयः अत्रि ऋषेः पुत्रः तथा भरद्वाजयोः शिष्यः च आसीत्। स आयुर्वेद विज्ञानस्य महान् विद्वान् तथा योग्यः अध्यापकः अपि अभवत्। तस्य अनेके शिष्याः सन्ति, ये च चिकित्सा जगति प्रसिद्धिम् आपन्। ते गुरोः सकाशात् प्राप्तज्ञानस्य प्रचार प्रसारं च कारितवन्तः। आत्रेयः चिकित्सा दर्शनस्य विषये नैकान् ग्रन्थान् अलिखत्। तत्प्रसिद्ध ग्रन्थस्य नाम आत्रेय संहिता भवति। तस्मिन् ग्रन्थे प्रायशः 4,65,001 श्लोकाः सन्ति। चिकित्सा विज्ञानस्य बृहत् ज्ञानकोशरूपेण आत्रेय संहिता प्रसिद्धा अस्ति। ग्रन्थारम्भे शिष्यान् वृत्ते यदायुर्वेद चिकित्सा शास्त्रं विशालं भवति, तद्गहनमध्ययनम् अपेक्षितम्। अतः एकस्मिन् जन्मनि ज्ञानप्राप्तिकरणमेव असम्भवं भवति। अस्मादस्मिन् ग्रन्थे जीवनार्थं यावत् ज्ञानं प्राप्यते तावता न सन्तुष्येत्। आत्रेयः आरम्भादेव आयुर्वेदविद्। स रोगाणां लक्षणस्य विषये बोधितवान्। नाडीश्वासयोः गतिविषये आलोचयामास।
असाध्यरोगाणां श्रेणीविभाजनं कारितवान्। शिष्याणां कृते केषां रोगाणां चिकित्सा करणीया, केषां रोगाणां चिकित्सा नैव कर्तव्या तद्विषये सः आदिष्टवान्। स पवन मृत् ऋतूनां विभिन्न परिस्थितिषु भविष्यमानानां रोगाणां प्रभावस्य विषये बोधयामास। तिक्ताम्लकषायादीनां स्वादुपदार्थानां सेवनेन शरीरस्योपरि कः प्रभावः पतति तद्विषये स्पष्टयामास। उष्णानुष्णजलयोः प्रभावविषये स्पष्टयामास। इत्थमेव दुग्ध ईक्षु तण्डुलादीनां गुण अन्न फल हारित व्यंजनानां गुणः मदिरायाः गुणागुणयोः विषये सम्यक् बोधितवान्। पशुपक्षिणां मांसे पौष्टिकतत्त्वानि विद्यन्ते तद्विषये स्पष्टयामास। स वातपीतकफादीनां रोगाणां वैज्ञानिकविवेचनम् अपि अकरोत्। स प्रश्नोत्तरमाध्यमेन अनेक प्रकाराणाम् औषधानां नामगुणादीनां विषये अत्रेय संहितायां प्राञ्जलरूपेण लिखितवान्। अत्रेयः आयुर्वेद विज्ञानस्य एक महत्वपूर्ण विख्यातः अध्यापकः आसीत्। तस्य 6 शिष्याः आसन्। तेषु शिष्यमण्डलीषु कश्यप भेल हरितादयः मुख्यायुर्वेदाचार्याः आसन्। तेषां नाम अपि स स्वग्रन्थे अत्रेय संहितायाम् उल्लेखयामास। तेपि अत्रेयं प्रामाणिकम् इति अमन्यन्त। तस्माद् अत्रेयः अपि स्वपुस्तके तेषां विषये वर्णयामास। चरकसंहितायां विवेचयामश्चेत् ज्ञातुं पारयेम यत् अत्रेयस्य नाम उत्तरदिशि विद्यमानस्य कैलासपर्वतात् दक्षिणात् उपकूलवर्तीं यावत् प्रसिद्धिं प्राप। अत्रेयः आरम्भे एव आयुर्वेदं विज्ञानस्वरूपेण रूपायितम् अकारयत्। अस्मादात्रेयम् आधुनिकायुर्वेद चिकित्सा विज्ञानस्य प्रवर्तकः इति सर्वैः मन्यते। तत्र कापि नास्ति अतिशयोक्तिः। यूनान देशस्य प्रसिद्धचिकित्सकेन हिप्पोक्रेटिस् महोदयेन साकम् अत्रेयं तुलयन्ति। हिप्पोक्रेटिस् अत्रेयौ च स्वस्वदेशेषु आयुर्वेदस्य व्याप्यान्धविश्वासं दूरयामासतुः। एताभ्यां प्राक् यूनान भारतयोः जनाः देवी प्रकोपाद् रोगाः जायन्ते इति अचिन्तयन् अतः तंत्रादिकं च कृतवन्तः। परन्तु
रोगस्योपचारं न चक्रुः हिपोक्रेटिस् आत्रेयो ऊचतुः यत् रोगाः देवदानवयोः प्रकोपात् न भवन्ति अपितु असावधानता कारणात् रोगाः जायन्ते अतः अस्मान् मुक्तिं प्राप्तुं समुचित चिकित्सा अपेक्षिता भवति तया चिकित्सया रोगस्योपशमः संभवति इदमेव विचित्रं यत् हिपोक्रेटिस् आडम्बरपूर्णान्धविश्वासे विश्वासम् अकरोत् किन्तु भारते अश्विनीकुमार धन्वन्तरी भारद्वाज पुनर्वसु आत्रेयादयः चिकित्साः निराडम्बरजीवनं व्यतियापयन् सर्वेषां प्रशंसार्हाः समभूवन् अतः अद्य एतावत् पर्यन्तं षष्ठभागस्य विषये वयम् आलोचनां कृतवन्तः श्वः सप्तमभागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।